ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಹೊಸ ಸಂವತ್ಸರದ ಮೊದಲನೇ ಶುಕ್ರವಾರ ಮತ್ತು ಈ ಶುಕ್ರವಾರದ ದಿನ ನಾವು ಶ್ರೀ ಕುಬೇರ ಅಷ್ಟಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಯಾವ ಭಕ್ತರು ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿ ಮತ್ತು ನಂಬಿಕೆಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಮತ್ತು ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳ್ತಾರೋ ಅವರಿಗೆ ಐಶ್ವರ್ಯ, ಸಂಪತ್ತು, ಸೌಭಾಗ್ಯ ಮತ್ತು ಸಮೃದ್ಧಿ ಲಭಿಸುತ್ತದೆ. ಈ ಸಂವತ್ಸರದಲ್ಲಿ ಹಣಕಾಸಿನ ತೊಂದರೆ ಕಾಡುವುದಿಲ್ಲ. ಅನಂತಾನಂತ ಸೌಖ್ಯ, ಅಂದರೆ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಮನೆಯಲ್ಲಿ ಶಾಂತಿ ಮತ್ತು ಸಂತೋಷ ನೆಲೆಸುತ್ತದೆ. ಕುಬೇರ ದೇವರಂತೆಯೇ ವೈಭವದ ಜೀವನ ದೊರೆಯುತ್ತದೆ. ಋಣಗಳೆಲ್ಲ ತೀರುತ್ತವೆ ಮತ್ತು ಸಮಸ್ತ ಸುಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇವತ್ತು ಯಾವ ಹಬ್ಬವನ್ನು ಆಚರಿಸಲಾಗುತ್ತದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಡಿ, ಎಲ್ಲವೂ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಗಿರಿಜಾ ನಾಯಕ್. ಗಿರಿಜಾ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಅಷ್ಟಲಕ್ಷ್ಮಿಯರಲ್ಲಿ ಮೊದಲನೆಯವರು ಯಾರು? ಎ ಆದಿಲಕ್ಷ್ಮಿ ತಾಯಿ, ಬಿ ಗಜಲಕ್ಷ್ಮಿ ತಾಯಿ, ಸಿ ಸಂತಾನಲಕ್ಷ್ಮಿ ತಾಯಿ, ಡಿ ಧನಲಕ್ಷ್ಮಿ ತಾಯಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಕುಬೇರ ಅಷ್ಟಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಕುಬೇರಾಯ ನಮಃ, ಓಂ ಶ್ರೀ ಅಷ್ಟಲಕ್ಷ್ಮಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. अव्ययोऽर्चन सम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोऽर्चन सम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोऽर्चन सम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोऽर्चन सम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोऽर्चन सम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोऽर्चन सम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोऽर्चन सम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोऽर्चन सम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोऽर्चन सम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोर्चनसम्प्रीतः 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 अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः। अव्यक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्यासमायुक्तः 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 अव्यक्तोऽमलविग्रहः। विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः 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 अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः वीतभयः अनन्तसमायुक्तः अव्यक्तोऽमलविग्रहः। अमृतभयः अनन्प्रियः अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः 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 अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः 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 विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः। अव्यक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अष्टलक्ष्म्या समायुक्तः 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 अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः। अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः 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 अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः। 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 अष्टलक्ष्म्या समायुक्तः अव्यक्तोऽमलविग्रहः। विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः।